पुनरप्यहमार्यां ताम् इदं वचनमब्रुवं त्वच्चो कविमुको रामो देवी सत्येन ते शपे रामे दुःखा विभूते च लक्ष्मण परितप्यते कथं चेद्भवति दृष्टा न काल परिशोचितुम् अस्मिन् मुहूर्ते दुःखानाम् अन्तं द्रक्ष्यसि भामिनी तावुभौ नरशार्दूलौ राजपुत्रौ परन्तपौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वाम्बरारोहे स्वपुरीं नयिता ध्रुवं यत्तु रामो विजानीयात् अभिज्ञानमणिन्दिते प्रीतिसञ्जननं तस्य प्रदातुं तत्त्वमर्हसि साभिवीक्ष्य दिशः सर्वा वेण्योद्घ्रतनमुत्तमम् मुक्त्वा वस्त्राद्दधौ मह्यं मणिमेतं महाबल प्रतिगृह्य मणिं दोर्भ्यां तव हेतो रघुप्रिय शिरसा सम्प्रणम्यै नामहमागमणि त्वरे गमणे च कृतोत्साहम् अवेक्ष्य वरवर्णिनी विवर्धमानं च हे मामुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदभाषिनी ममोत्पतनसम्भ्रान्ता शोकवेगसमाहता मामुवाच ततः सीता सभाग्योऽसि महाकपे यद्रक्ष्यसि महाबाहुं रामं कमललोचनं लक्ष्मणं च महाबाहुं देवरं मे यशस्विनं सीतयाप्येवमुक्तोऽहं अब्रुवं मैथिलीं तथा पृष्ठमारोह मे देवी क्षिप्रं जनकनन्दिनी यावत्ते दर्शयां यद्य स्वसुग्रीवं सलक्ष्मणं राघवं च महाभागे भर्तारमसि तीक्ष्णे साब्रवीन्मां ततो देवी नैष धर्मो महाकपे यत्ते पृष्टं शिशेवेऽहं स्ववशहरिपुङ्गव पुरा च यदहं वीर स्पृष्टा गात्रेषु रक्षसा तत्राहं किं करिष्यामि कालेनोपणिपीडिता गच्छ त्वं कपेशार्दूल यत्र तौ नृपते सुतौ इत्येवं सा समाभाष्य भूय सन्देष्टुमास्थिता हनूमन् सिंहसंकाशो तावुभौ रामलक्ष्मणौ सुग्रीवं च सहमात्यं सर्वान् ब्रूया अनामयम् यथा च स महाबाहो मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् तत् त्वामाख्यातुमर्हसि
idam chativram mama shoka vegam raksho virevi paribhatsanam cha bruyastu ramasya gata samipam shivaschate dvastu hari pravira etat tavaryanrupasam yatasa Sita vachaprah vishadapurvam etaccha buddhva gaditam yatatvam shraddhasvaksitam kushalam samagram Ityashe Srimad Ramayane Valmikye Adikavye Sundarakande Saptashashtitama Sargaha